सशंख चक्रं सकीर्तकुण्डलं सफेदवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभप्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। सत्यनारायण प्रभु श्री परमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसारबन्धन विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे नमः। समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभु विष्णवे वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकमदैवतं लोके किङ्वाप्येकमपरायण सुवन्तः प्राप्नुरमानवासुखं कोधर्मं सर्वधर्माणां भवतः परमो मतः किङ्कपरमुच्यते जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं त्वं नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन्स्त्वं नमस्तस्याच्यमानस्तमेव अनादिनिधनं विष्णु सर्वलोकमहेश्वर लोकाध्यक्षं स्वं नित्यं सर्वदुःखातिगो भवे ब्रह्मण्यं सर्वधर्मं लोकानां निर्विवर्धन लोकनाथं महर्भूतं सर्वभूताभवद्भां एष मे सर्वधर्माणां धर्मो अधिकतमो मतः जलभर्त्या पुण्डरीकाक्षस्त्वयि अर्थे नरं सदा परमं यो महत्येजः परमं